We will chant today the 71st shloka of chapter 2. Vihaya kaman yas sarvan pumanscharati nisprihaha Vihaya kaman yas sarvan pumanscharati nisprihaha Nirmamo nirahankaraha Shantimadhigacchati Nirmamo nirahankaraha Shantimadhigacchati The whole shloka twice altogether. Vihaya kaman yas sarvan pumanscharati nisprihaha nirmamo nirahankaraha sashantimadhigacchati Vihaya kaman yas sarvan pumanscharati nisprihaha Nirmamo nirahankaraha sashantimadhigacchati. शांतिम अधिगच्छति. शांति इति पदम सर्वत्र सर्वभाषासु अस्ति. शांति गुरुः मंत्रः एवं शतशः शब्दाः संस्कृतस्य शब्दाः ऑक्सफर्ड डिक्शनरी मध्ये एव सन्ति. कुत्र सन्ति? कुत्र? ऑक्सफर्ड डिक्शनरी मध्ये. शान्तिः इति वयं सर्वे जानीमः. तेलुगुजनान् पृच्छामः शान्तिः इति अस्माकं भाषायाः पदम् इति भावयन्ति. कन्नडजनान् पृच्छामः शान्तिः शान्तिः इति कन्नड भाषा पदम्. मराठी जनान् पृच्छामः शांति ही अस्माकं पदम. ये हमारा है. अस्माकं अस्माकं इति वदन्ति. अतः संस्कृतं सर्वेषाम् अस्माकं सर्वेषाम् अस्माकं संस्कृतज्ञानां सर्वे अस्मदीयाः सर्वे अस्मदीयाः. केचन युष्मदीयाः भवदीयाः नास्ति. संस्कृतलोके तादृशसङ्कुचितभावस्य प्रवेश एव नास्ति. यतोहि संस्कृतं विश्वजनभाषा. अस्माकं मातृभाषाः भिन्नाः. कन्नडिगाः कन्नडं, तमिळ्जनानां तमिळ्. किन्तु सर्वेषां जनानां भाषा संस्कृतं. सर्वमातृभाषा. अतः सर्वाणि पदानि अत्र
अस्मदीयभाषासु नानारूपेण किञ्चित् किञ्चित् भिन्नस्वरूपेण लभ्यन्ते। अतः भगवद्गीता संस्कृतभाषायामस्ति, रामायणं संस्कृतभाषायामस्ति, महाभारतं संस्कृतभाषायामस्ति, श्रीमद्भागवतं संस्कृतभाषायामस्ति, पञ्चतन्त्रं संस्कृतभाषायामस्ति। पञ्चतन्त्रकथा, अमरचित्रकथा वयं सर्वे जानीमः। ताः कथाः कुत्र सन्ति? मूलं संस्कृते, सर्वभाषासु सन्ति। जगति विद्यमानासु सर्वासु भाषासु तन्त्रकथाः सन्ति इति श्रूयते। पञ्चतन्त्रकथा, जातककथा, बृहत्कथा, कथासागरः, एवं कथा साहित्यं संस्कृते। अतः संस्कृतं केषाञ्चन भाषा, पुरोहितानां भाषा, केवलं संस्कृतकार्यकर्तॄणां भाषा तथा नास्ति। अतः शान्तिः सर्वेषाम् अपेक्षिता। सर्वे यच्च कार्यं कुर्वन्ति शान्त्यर्थं कुर्वन्ति, पुष्ट्यर्थं कुर्वन्ति, तुष्ट्यर्थं कुर्वन्ति। शान्तिः, पुष्टिः, तुष्टिः, आयुष्यम्, आरोग्यं, स्वास्थ्यं, सर्वाणि एतानि पदानि संस्कृतस्यैव पदानि। सर्वत्र इदानीं स्वास्थ्यकेन्द्रं, स्वास्थ्यम् आरोग्यकेन्द्रम्, आरोग्यधाम, आरोग्यम् अपि संस्कृतं, धाम अपि संस्कृतं। श्रुतिमन्दिरं, श्रुतिः अपि संस्कृतं, मन्दिरम् अपि संस्कृतम्। अतः संस्कृत न ज्ञायते। अत्र वर्तते कीटः, अत्र मनसि कीटः वर्तते। अतः वयम् अन्यथा भावयामः। संस्कृतं केषाञ्चन अस्मदीयं न ज्ञायते। मनः स्थापनीयं, मनः तत्र स्थापनीयम्। अस्माकं मनसि विद्यमानः प्रविष्टः कश्चन कीटः, भाषाकीटः। भाषा महान् कीटः। इदानीं भाषा नाम्ना कोलाहलः, मरणं, संघर्षः, युद्धं प्रवर्तते। नहीं, भाषायाः तथा स्वरूपं नास्ति। संस्कृतं तु भाषा एव न, संस्कृतम् अतिभाषा, संस्कृतं परिभाषा, संस्कृतं विभाषा, संस्कृतं प्रभाषा। अर्थात् भाषा जातौ प्रविष्टा भाषा संस्कृतं न, तत्रैव भ्रमः। भाषा इति केचन कोलाहलं कुर्वन्ति। तेन कारणेन संस्कृतस्य विषये अस्मदीया इति भावः गतः। एते केचन कोलाहलं कुर्वन्ति, नृत्यं कुर्वन्ति, तेषां भाषा। अस्मदीयभाषा का? अस्मदीयभाषा हिन्दीभाषा। श्रीगन्नडं गल्गे, श्रीगन्नडं गल्गे, तमिळ् वाळ्गे। एतादृश दुर्भावः भाषाविषये उत्पन्नः। कारणं ये भाषा कोलाहलः, कीटं निस्सारयामः। अत्र विहाय त्यक्त्वा, किं त्यक्त्वा? कामान्। कामः सर्वे जानन्ति, सर्वेषाम् अस्माकं मनसि कामः अस्त्येव। अतः कामः इति शब्दः अपि परिचितः। कामान् यः सर्वान् पुमान् चरति निःस्पृहः। स्पृहा, इच्छारहितः, कामरहितः, स्पृहारहितः, निर्ममः, ममकाररहितः, मदीयः, अस्मदीयः। एतादृश अहङ्कारः नास्ति। निरहङ्कारः। कति गुणाः? कामत्यागः, स्पृहात्यागः, ममत्वत्यागः, अहङ्कारत्यागः, एवं चतुर्विधत्यागः अत्र वर्तते।
चतुर्विध त्यागं करोति चेत् चतुर्विधान् एतान् दोषान् त्यजति चेत् कश्चन त्यजति परित्यजति तदानीं शान्ति। यदि शान्तिः अपेक्षितः तर्हि अत्र अकाण्डताण्डवं डान्स् अत्र न स्यात्। कस्य डान्स्? कामस्य डान्स्, स्पृहा डान्स्, ममकार डान्स्, अहंकार डान्स्. These both type of dances are devil dances, very dangerous devil dances, satanic, Satan इति उच्यते. तादृशं यदि त्यजति तर्हि शान्तिः आगच्छति.